सर्वेभ्य नमो नमः सुप्रभातम् अहं शिंदे अमूल अस्मि लातूर्मध्ये शारदा संस्कृत क्लासेस् इति नाम्ना विशेषवर्गं चालयामि। अधुना यूयं सर्वे द्रष्टुं शक्नुवन्ति। नवमी कक्षायाः छात्राः अस्माकं पुरतः सन्ति। तर्हि एते सर्वे छात्राः संस्कृतभाषायां सम्यक्तया अभ्यासं कुर्वन्ति, तथा च 100% गुणाः 20% गुणाः अपि स्वीकुर्वन्ति। अधुना विद्यालयस्य घटकचास्नी परीक्षा समाप्ता। बहवः छात्राः विद्यालयस्य परीक्षायां 100% 20% गुणाः स्वीकर्तुं शक्नुवन्तः। तर्हि अहं मनसा आनन्देन व्यक्तं करोमि। एतासादृशाः सर्वे छात्राः संस्कृतभाषायाः अध्ययनं कृत्वा संस्कृतभाषायाः सम्यक्तया ज्ञानं प्राप्तं